नमस्सर्वेभ्यः सुस्सायं च। अद्य संस्कृतसाहित्यस्य इतिहासं पठामः। तत्र आदौ महाकाव्यस्य इतिहासं पठामः। महाकाव्यस्य प्रारम्भः क्रिस्तोः पश्चात् प्रथमशताब्द्यां कालिदासः 19 सर्गयुक्तं रघुवंशं लिखितवान्। स एव 17 सर्गयुक्तं कुमारसम्भवमपि लिखितवान्। क्रिस्तोः पश्चात् प्रथमशताब्द्यां नास्ति, चतुर्थशताब्द्यां बुद्धघोषः पद्यचूडामणि नाम महाकाव्यं लिखितवान्। पद्यचूडामणि महाकाव्ये 10 सर्गाः वर्तन्ते। अनन्तरं षष्ठशताब्द्यां भारवी किरातार्जुनीयं लिखितवान्। किरातार्जुनीये 18 सर्गाः वर्तन्ते। तस्मिन्नेव शताब्द्यामुत षष्ठशताब्दस्य उत्तरार्धे सप्तमशताब्दस्य पूर्वार्धे कुमारदासः जानकीहरणं लिखितवान्। जानकीहरणं नाम महाकाव्ये 20 सर्गाः सन्ति। सप्तमशताब्द्यां भट्टिः भट्टिकाव्यम् उत रावणवधः नाम महाकाव्यं लिखितवान्। तस्मिन् महाकाव्ये 22 सर्गाः वर्तन्ते। अष्टमशताब्द्यां माघः शिशुपालवधं लिखितवान्। तत्र 20 सर्गाः वर्तन्ते। अनन्तरं नवमशताब्द्यां हरिश्चन्द्रः धर्मशर्माभ्युदयं नाम महाकाव्यं लिखितवान्। धर्मशर्माभ्युदये 21 सर्गाः वर्तन्ते। नवमशताब्द्यामेव राजानकरत्नाकरवागीश्वरः हरविजयं नाम महाकाव्यं लिखितवान्। तस्मिन् महाकाव्ये 50 सर्गाः वर्तन्ते। तस्यामेव शताब्द्यां नवमशताब्द्यां वासुदेवः नाम केरलकविः नलोदयं नाम महाकाव्यं लिखितवान्। तत्र 4 सर्गाः एव सन्ति। नवमशताब्द्यामेव शिवस्वामी कप्पणाभ्युदयं नाम महाकाव्यं लिखितवान्। तत्र 20 सर्गाः वर्तन्ते। नवमशताब्द्यां वा 12शताब्द्यां वा कविराजः राघवपाण्डवीयं नाम महाकाव्यं लिखितवान्। 11शताब्द्यां क्षेमेन्द्रः रामायणमञ्जरी भारतमञ्जरी बृहत्कथामञ्जरी च लिखितवान्। 11शताब्द्यामेव केरलीयः कृष्णलीलाशुकः उत बिल्वमङ्गलः गोविन्दपट्टाभिषेकं नाम महाकाव्यं लिखितवान्। गोविन्दपट्टाभिषेके 12 सर्गाः सन्ति। 12शताब्द्यां वाग्भटः नेमिनिर्माणं लिखितवान्। मङ्खकः श्रीकण्ठचरितं लिखितवान्। श्रीकण्ठचरिते 25 सर्गाः सन्ति। 12शताब्द्यामेव धनञ्जयः राघवपाण्डवीयम् उत द्विसाधनकाव्यम् इत्यपि तस्य नाम अस्ति। राघवपाण्डवीयम् इति महाकाव्यस्य अपरनाम वर्तते द्विसाधनकाव्यम्। 12शताब्द्यामेव श्रीहर्षः नैषधीयचरितं नाम 20 सर्गयुक्तं महाकाव्यं लिखितवान्। किन्तु तत्र 60 सर्गाः सन्ति। इदानीं केवलं 22 सर्गाः एव उपलभ्यन्ते इत्यपि श्रूयते, न जाने।
नैषधीयचरितं नैषधं विद्वदौषधं शास्त्रकाव्यम् इति नाम्नि च प्रसिद्धमस्ति। अनन्तरं त्रयोदशतमशतके शताब्द्यां कृष्णानन्दः 15 सर्गयुक्तं सहृदयानन्दं नाम महाकाव्यं लिखितवान्। त्रयोदशशताब्द्यामेव वेङ्कटनाथः, तस्य अपरनाम वर्तते वेदान्तदेशिकः, सः यादवाभ्युदयं नाम 24 सर्गयुक्तं महाकाव्यं लिखितवान्। त्रयोदश शताब्द्याः उत्तरार्धे 14 शताब्द्याः पूर्वार्धे विद्यानाथः बालभारतं नाम 20 सर्गयुक्तं महाकाव्यं लिखितवान्। 15 शताब्द्यां कैरळीयः सुकुमारकविः 12 सर्गयुक्तं श्रीकृष्णविलासं नाम महाकाव्यं रचितवान्। तस्यामेव शताब्द्यां 15 शताब्द्यां कैरळीयः वासुदेवकविः युधिष्ठिरविजयं नाम यमककाव्यं लिखितवान्। तस्मिन् यमककाव्ये 21 सर्गाः सन्ति। अनन्तरं 16 शताब्द्यां रामचन्द्रः रसिकरञ्जनं नाम महाकाव्यं लिखितवान्। 17 शताब्द्यां नीलकण्ठदीक्षितः 12 सर्गयुक्तं शिवलीलार्णवं नाम महाकाव्यम् अलिखत्। नीलकण्ठदीक्षितः एव 8 सर्गयुक्तं गङ्गावतरणं नाम महाकाव्यमपि लिखितवान्। 7मशताब्द्यामेव राजचूडामणिदीक्षितः 10 सर्गयुक्तं रुक्मिणीकल्याणं नाम महाकाव्यं लिखितवान्। एवं चक्रकविः 8 सर्गयुक्तं जानकीपरिणयं नाम महाकाव्यं लिखितवान्। चिदम्बरकविः 17 शताब्द्यां राघवपाण्डवयादवीयं नाम महाकाव्यं लिखितवान्। एवं हरदत्तसूरिः राघवनैषधीयं नाम महाकाव्यमपि लिखितवान्। अनन्तरं 17 शताब्द्याः उत्तरार्धे 18 शताब्द्याः पूर्वार्धे रामभद्रदीक्षितः पतञ्जलिचरितं नाम 8 सर्गयुक्तं महाकाव्यं लिखितवान्। एवं महाकाव्यस्य इतिहासः वर्तते। इदानीं चरित्रकाव्य इतिहासकाव्यानि सन्ति खलु, तस्य चरित्रकाव्यानि सन्ति, तस्य इतिहासं पठामः। तत्र आदौ क्रिस्तोः पश्चात् प्रथमशताब्द्याम् अश्वघोषः बुद्धचरितं सौन्दरानन्दं चेति ग्रन्थद्वयं लिखितवान्। पञ्चमशताब्द्यां प्रवरसेनः सेतुबन्धं रावणवधं सेतुकाव्यम् एक एव ग्रन्थः अस्ति, तस्य नामानि वर्तन्ते। सेतुबन्धं नाम काव्यस्य अपरनामानि सन्ति रावणवधं सेतुकाव्यं चेति। ग्रन्थं नो चेत् काव्यमिदं प्राकृतभाषायां लिखितं वर्तते। अनन्तरं सप्तमशताब्द्यां बाणभट्टस्य हर्षचरितं नाम काव्यं वर्तते। महेन्द्रवर्मणः नो चेत् महेन्द्रविक्रमस्य, तस्य नामद्वयम् अस्ति, महेन्द्रवर्मा महेन्द्रविक्रमः चेति। तस्य मत्तविलासप्रहसनं नाम ग्रन्थः अपि सप्तमशताब्द्यामेव लिखन् आसीत् सः। अनन्तरम् अष्टमशताब्द्यां वाक्पतिराजः गौडवहो द
प्राकृतभाषायां गौडवहो इति संस्कृते गौडवधः नाम काव्यं लिखितवान्। अनन्तरम् 11तमशताब्द्यां पद्मगुप्तः परिमलः वा नवसाहसाङ्गचरितं नाम ഇതിഹാസകാവ്യം लिखितवान्। 11शताब्द्यामेव बिल्हणः विक्रमाङ्गदेवचरितं नाम चरित्रकाव्यं लिखितवान्। विक्रमाङ्गदेवचरिते 17 सर्गाः सन्ति। 12शताब्द्यां कल्हणः राजतरङ्गिणी लिखितवान्। हेमचन्द्रः कुमारपालचरितं लिखितवान्। कुमारपालचरिते 28 अध्यायाः सन्ति। 12शताब्द्यामेव चन्द्रकविः पृथ्वीराजविजयं नाम काव्यं लिखितवान्। तत्र 8 अध्यायाः सन्ति। 12शताब्द्याः उत्तरार्धे 13शताब्द्याः पूर्वार्धे च जल्हणः सोमपालविलासः नाम काव्यं लिखितवान्। 13शताब्द्याः पूर्वार्धे 14शताब्द्याः उत्तरार्धे च विद्यानाथः प्रतापरुद्रेशो भूषणं नाम काव्यं लिखितवान्। विद्यानाथः अगस्त्यः इत्यपि नाम्नि प्रसिद्धः वर्तते। 14शताब्द्यां गङ्गादेवी मधुराविजयं नाम काव्यं लिखितवती। 15शताब्द्यां वामनभट्टबाणः वेमभूपालचरितं नाम चरित्रकाव्यं लिखितवान्। 16शताब्द्यां राजनाथः अच्युतरायाभ्युदयं नाम काव्यं लिखितवान्। 17शताब्द्यां रामभद्राम्बा रघुनाथाभ्युदयं नाम 12 अध्याययुक्तं चरित्रकाव्यं लिखितवान्। 17शताब्द्यामेव यज्ञनारायणः रघुनाथविजयं नाम ഇതിഹാസകാവ്യം लिखितवान्। 20तमशताब्द्यां कैरलीयः AR राजराजवर्मा आङ्ग्लसाम्राज्यं नाम चरित्रकाव्यं लिखितवान्। एवं चरित्रकाव्यानि अपि समाप्तानि। इदानीं शृङ्गारकाव्यानि पश्यामः। तत्र क्रिस्तोः पूर्वं 2शताब्द्यां सातवाहनः हालः वा गाथासप्तशती उत सातवाहनसप्तशती नाम ग्रन्थं लिखितवान्। सातवाहनसप्तशती नाम ग्रन्थे यथा नामैव सूचयति 700 श्लोकाः वर्तन्ते। अनन्तरं क्रिस्तोः पश्चात् प्रथमशताब्द्यां कालिदासः मेघदूतं मेघसन्देशः वा लिखितवान्। तत्र 15,100 श्लोकाः सन्ति, पद्यानि सन्ति। पुनः ऋतुसंहारे 44 पद्यानि वर्तन्ते। कालिदासः एव शृङ्गारतिलकं, पुष्पबाणविलासः, राक्षसकाव्यं चेति काव्यानि अपि लिखितवान्। 6शताब्द्यां खडकर्परः 22 सर्गयुक्तं खडकर्परकाव्यं लिखितवान्। 7शताब्द्यां भर्तृहरिः शृङ्गारशतकं नाम ग्रन्थम् अलिखत्। तत्र 100 पद्यानि वर्तन्ते।
शृङ्गारशतके। अष्टमशताब्द्याम् अमरुकशतकं लिखितवान्। अमरुकशतके अपि 100 पद्यानि वर्तन्ते। अनन्तरम् एकादशशताब्द्यां बिल्हणः चौरपञ्चाशिका लिखितवान्। चौरपञ्चाशिकायां 50 पद्यानि सन्ति। द्वादशशताब्द्यां धोयी पवनदूतं लिखितवान्। जयदेवः गीतगोविन्दम् अष्टपदी वा लिखितवान्। तत्र 12 सर्गाः सन्ति। अनन्तरं त्रयोदशशताब्द्यां वेङ्कटनाथः वेदान्तदेशिकः वा यः यादवाभ्युदयं लिखितवान् सः एव हंससन्देशमपि लिखितवान्। पञ्चदशशताब्द्याम् उद्दण्डकविः कोकिलसन्देशं लिखितवान्। वामनभट्टबाणः यः वेमभूपालचरितं लिखितवान् सः हंससन्देशः लिखितवान्। षोडशशताब्द्यां रूपगोस्वामी अपि हंससन्देशं लिखितवान्। सप्तदशशताब्द्यां वासुदेवः भृङ्गसन्देशं लिखितवान्। सप्तदशशताब्द्यामेव जगन्नाथपण्डितः भामिनीविलासं लिखितवान्। एवं शृङ्गारकाव्यानि अपि समाप्तानि। अग्रे श्वः पठामः। धन्यवादः।